सर्वेभ्य नमो नम नमाश्रेष्ठ मनुमपिशची पुत्रमत्रस्वरूपं तस्याग्राजमुरुपुरी माथुरी गोष्ठवाचीं राधाकुंदं गिरिवरमहो राधिका माधवाशं प्राप्तो यस्य प्रतिति कृपया श्रीगुरुं तां नतोऽस्मि। सर्वेभ्यः नमो नमः। गुरुभ्यः नमो नमः। एकं विषयम् अतीव विशिष्टं वक्तुकामोऽस्मि अद्य। केनचित् अद्वैतवादिना उपनिषद्विषये मे विवादोऽभूत्। सावदित् यदुपनिषदं वैष्णवव्याख्यानानि च व्याख्यानानि तानि न साधु इति। मया उत्तरम् एव अवचातं प्रति यतत्र भवद्भिर्न्यगादि तत्त्वनृतमित्यभाति प्रस्थानत्रयीषूपनिषादन् द्रधीयन् स्थानम् एवेति इति विश्रुतं बहुधा। वस्तुतः मुनिशस्त्राणि सभाष्यं सचीकञ्च अवबोध्यान्येव भवेयुः। तत्तत् स्पष्टीकरणाय माध्वरामानुजप्रभृतयो महाचार्यस्तेषां ग्रन्थानां व्याख्यानानि संरचयञ्चाकुरुः। वैष्णवा उपनिषदम् अपूर्वाणि नव्यानि अर्थानि उपस्फूचिष्यत। भगवद्विषयात्वात् भक्तिरासत्वाच्च इमे ग्रन्थाः एव। अन्यथा उपनिषद्भाषापरोक्षत्वात् सुदूष्करमेवावगाम्या न यथा पुराणानि भगवद्गुणलीलादि स्पष्टतया प्रतिपादयन्ति इत्यावत्। नमो नमः। हरे कृष्ण।